हरिः ॐ गणपतये नमः। श्रीब्रह्मणस्पति सूक्तम्। उत्तिष्ठ ब्रह्मणस्पते देवायन्तस्त्वये माहि उपप्रायन्तु मरुतः सुदानव इन्द्रप्रासुर्भवास च त्वामिद्धि सहस्रपुत्रमर्त्य उपब्रूते धनेहिति सुवीर्यं मरुत आश्वासय्यं दधीत्यो आचिक्षे प्रेतो ब्रह्मणस्पतिः प्रदिव्येतो सुमृता अक्षावीरं नर्यं पङ्क्तिराधसं देवाजजियं नयन्तु नः। युवाघते ददाते सुनरं वसु सधत्ते अक्षितिस्रवः तस्मा इलं सुविरामाजजामहि सोप्रतोर्तिमने असं नूनं ब्रह्मणस्पतिर्मन्त्रं वदत्युख्यं यस्मिन्निन्द्रो वरुणो मित्रो अय्यामा देवा ओङ्कासि चक्रिरे तामिदगोच्यमा विदधेषु सम्भुवं मन्त्रं देवा आनीयसम् इमां च वाचं प्रतिहयथा नरो विश्वे त्वामाभ अस्मवत् को देवायन्तामस्मपासजनं को वृक्तवर्यखं प्रप्रदास्वान् पस्त्याभिरस्थितान्तर्वावतक्षयं दधे उपक्षतरं पृञ्चीत हन्तिराजभिर्भये चित्तसुक्षितिं दधे नास्यावर्ता न तरुता महाधने नारभे अस्ति वज्रणः नारभे अस्ति वज्रणः नारभे अस्ति वज्रणः। हरिः ओम्।